व्योम ज्ञातगेहाय दक्षिणामूर्तये नमः। नमः शिवाय। चतुर्थ विश्व संस्कृत दिवसस्य अवसरे अस्य कार्यक्रमस्य अध्यक्षः डॉक्टर निर्मल मणि अधिकारी महोदयः, अस्य कार्यक्रमस्य प्रमुख अतिथयः प्रमुखतारूपेण राडा राजाराम शुक्ल महावागः, कुलपतिचरः संपूर्णानन्द संस्कृत विश्वविद्यालयः, विशिष्ट अतिथयः नेपाल संस्कृत विश्वविद्यालयस्य उपकुलपतयः प्राडा यादव प्रसाद प्रकाश लामिछाने महाभागः, तथैव विशिष्ट अतिथयः नेपाल संस्कृत विश्वविद्यालयस्य शिक्षाध्यक्ष पदं अलंकुर्वाणः भीम खतेवडा महोदयः, जयतु संस्कृतम् इति संस्थाया महासचिवः डॉक्टर नवराज कट्टेल महोदयः, सनातन धर्म महासंघ इति संस्थाया उपाध्यक्षः डॉक्टर माधवप्रसाद पाण्डेयः, कार्यक्रम संयोजकः विश्व संस्कृत कार्य परिषदः डॉक्टर गोविंद शरण उपाध्यायः, वाल्मीकि विद्यापीठस्य प्राचार्यः राणा भागवत ढकाल महोदय, इदानीं ते महानुभावः अत्र कार्यक्रमे सन्ति आगमिष्यन्ति इति मन्ये। जैनमुनि महाभागा तथैव अन्ये गुरवः अस्मिन् कार्यक्रमे अस्मिन् कार्यकक्षे समागतः ये विद्वांसः विदुष्यतः भ्रातरः भगिन्यश्च, समयः अधिकः जातः नाधिकं वक्तव्यं वर्तते मम। संस्कृतभाषा विश्वभाषा इति जने कथ्यते। संसारे उपलभ्यमानेषु साहित्येषु संस्कृत साहित्यं सर्वोत्तममिति जनै कथ्यते इति सत्यमेव सर्वे स्वीकुर्वन्ति, परन्तु पूर्वभक्तिभिः उक्तं यत् संस्कृति सर्वाणि वस्तूनि सन्ति इति तत् नै सत्यमिति मन्ये, चेत् वयं कार्यरूपेण प्रदर्शितुं नै शक्नुमः, तर्हि अस्माकं पार्श्वे अयम् अस्ति एषा सा इत्यादि कथनेन किं भवति। यथा अस्माकं पार्श्वे एका समस्या वर्तते, सा समस्या आङ्ग्लभाषाभाषिणां नास्ति। आङ्ग्लभाषाभाषिणः जनाः आङ्ग्लभाषायां फ्लुएन्स् इति धाराप्रवाहरूपेण ते वदन्ति, तेषां तासां समस्या नास्ति भाषारूपेण, परन्तु अस्माकं पार्श्वे ये संस्कृत अध्ययन अध्यापनवर्ती शिक्षकाः प्राध्यापकाः छात्राश्च सन्ति, तेषां सा समस्या वर्तते। सा समस्या कुण्ठा इति रूपेण आङ्ग्लभाषायां हेसिटेशन् इति, नेपालीभाषायां सङ्कोचः इति, अस्माकं पार्श्वे सङ्कोचः वर्तते। सा कुण्ठा अस्मान् बाधते। यदा वयं संस्कृतभाषाम् अधीयानः प्राध्यापकाः छात्राश्च संस्कृतभाषायाः माध्यमेन व्यवहारं नै कुर्मः चेत् तर्हि कथमस्य संस्कृतभाषायाः प्रसारः प्रसारः स्यात्। अतः अहम् अस्मिन् दिवसे विश्वसंस्कृतदिवसस्य सन्दर्भे एकः सङ्कल्पः अस्माभिः करणीयः इति मन्ये। इतः परं यत्र वयम् उपस्थितौ भविष्यामः, भवतु गृहे
पाठशालायां पाठशालायां विश्वविद्यालयस्य कक्षा कक्षासु कक्षायां मार्गे आपणे च यत्र कुत्रापि वयं गच्छामः तत्र संस्कृतभाषायाः माध्यमेन व्यवहारः स्यात्। अनेन संस्कृतभाषायाः प्रवर्धनं कर्तुं शक्यते। अन्यथा वयं संस्कृतभाषायां भ्रमः चेत् अन्यै जनैः कथयन्ति एव ये विद्वांसः संस्कृतभाषायां वदन्ति परन्तु कार्यक्षेत्रे तथैव ते पारङ्गता नै सन्ति इति आक्षेपः वयम् अस्माभिः भुक्तम् अस्माभिः गृहीतम्। अतः जरो किलो संस्था इति इदानीं सञ्चाल्यमानः वर्तते। संस्थायाः अध्यक्षमहोदयः निर्मलमणिमहोदयः अत्र विराजमानः, तथैव जयतु संस्कृतम् इति संस्थायाः महासचिवः नवराजकट्टेलमहोदयः, तथैव बालविद्यापीठस्य साहित्यविभागस्य विचक्षणः मुकुन्दलामिछानेमहोदयः, अन्येपि भ्रातरः अत्र सन्ति। समेषां कर्तव्यं भवति यत् अस्माभिः सर्वदैव संस्कृतभाषायाः माध्यमेन व्यवहारः कर्तव्यः भवति। अनेनैव अस्माकम् उद्देश्यं साफल्यं भविष्यति। अन्यथा तु वासना एव ज्ञाना एव प्रदूषणा एव भविष्यति। अतः इत्युक्त्वा समयम् अधिकं नास्ति, समयः गते एव इत्यैव इत्युक्तैव अत्रैव विरमामि। जयतु संस्कृतं, जयतु अस्माकं सनातनधर्मः, जयतु अस्माकं जयतु नेपालदेश। सम्यक् सम्यक्, जयतु नेपालदेश। न जाने नेपालदेशस्य अवस्था इदानीं कीदृशी वर्तते, वयं जानीमः। अत्र धर्मभ्रष्टः धर्मभ्रंशकः यत्र तत्र सर्वत्र दृश्यन्ते। न जाने ते कुत्र किं करिष्यन्ति, न जाने अस्माकं कीदृशी अवस्था भविष्यति, न जाने देशस्य कीदृशी अवस्था भविष्यति, न जाने। परं नेपालस्य जय भवेत्। जयतु नेपालदेशः, जयतु संस्कृतम् इत्यैव विरामे। भवतु सर्वमङ्गलं, धन्यवादः। यस् भिडियोलाई लाइक कमेन्ट र शेयर गर्न नबिर्सिनु होला। फेरि यस्तै रोचक भिडियोहरू हेर्नका लागि यस च्यानललाई सब्स्क्राइब गरेर घन्टी बजाइदिनु होला।